अहमस्मि प्रथमजा ऋतस्य पूर्वम् देवेभ्यो अमृतस्य नाभिः यो मा ददाति स हि देवमावाह। अहमन्नमन्नमदन्तमग्नि पूर्वमग्नेरभिदहत्यन्नम् यत्तोहासादे अहमुत्तरेषु व्यात्तमस्य पशवः सुजम्भम् पश्यन्ति धीरा प्रचरन्ति पाकाः। जहाम्यन्यन्न जहाम्यन्यम् अहमन्नं वशमिच्चरामि समानमर्धम् पर्येमि भुञ्जते को मामन्नं मनुष्योदयेत परागे अन्नं निहितं लोक एतत् विश्वैर्देवैर्पितृभिर्गुप्तमन्नम् यदद्यते लुप्यते यत्परोप्यते शततमी सा तनूर्मे बभूव महान्तौ चरो सकृदुग्धेन पप्रौ दिवम् च वृष्टिपृथिवीम् च साकम् तत्सम्पिबन्तो न मिनन्ति वेधसः। नैतद्भूयो भवति नोकनीयः अन्नम् प्राणमन्नमपानमाहुः अन्नम् मृत्युम् तमु जीवातुमाहुः अन्नम् ब्रह्माणो जरसम् वदन्ति अन्नमाहुः प्रजननम् प्रजानाम् मोघमन्नम् विन्दते अप्रचेताः। सत्यम् ब्रवीमि वधैत्सतस्य नार्यमणम् पुष्यति नो सखायम् केवलाघो भवति केवलादि अहम् मेघस्तनयन्वर्षन्नस्मि मामदन्त्यहमद्यन्यान् अहगुंसदमृतो भवामि मदादित्यादि सर्वे तपन्ति। देवीं वादमजनयन्त देवा।